तत्र अस्माभिः उपोद्घातरूपेण के प्रसिद्धाः आसन् न्यायव्याख्यातारः इति किञ्चित् चिन्तितम्। तत्प्रसङ्गे अस्मिन् ग्रन्थे यत् पद्यं मुद्रितमासीत् तदादाय व्याख्यापि दृष्टा। इदानीं प्रथमं सूत्रं वदामि, अनुवदतु, तदनन्तरं व्याख्यां पश्यामः। प्रमाणप्रमेय संशयप्रयोजन दृष्टान्त अवयवतर्क निर्णयवाद जल्पवितण्डा हेत्वाभास छल जाति निग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः। पुनरेकवारं वदामि। प्रमाणप्रमेय संशय प्रयोजन दृष्टान्त सिद्धान्त अवयवतर्क निर्णयवाद जल्पवितण्डा हेत्वाभास छल जाति निग्रहस्थानानां तत्त्वज्ञानान् निःश्रेयसाधिगमः। इति प्रथमं सूत्रम्। द्वितीयं सूत्रम् अत्र नास्ति, तदपि वदामि, अनन्तरं लिखतु, अनन्तरं पश्यामः। दुःखजन्म प्रवृत्ति दोषमिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायात् अपवर्गः इति द्वितीयं सूत्रम्। पुनः वदति। दुःखजन्म प्रवृत्ति दोषमिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायादपवर्गः अपवर्गः इति द्वितीयं सूत्रम्। अपवर्गो नाम मोक्षः। तत्र एवम् उच्यते, प्रथमे सूत्रे निःश्रेयसाधिगमः इति उच्यते, द्वितीये च सूत्रे अपवर्गः इति उच्यते। तथा च प्रत्येकस्मिन् शास्त्रे तत्त्वज्ञानं भवति, तत्त्वज्ञानात् निःश्रेयसप्राप्तिः इति उभयं वर्ण्यते। तत्तच्छास्त्रानुगुणं तत्त्वज्ञानं, तत्तच्छास्त्रानुगुणं निःश्रेयसः इति उभयं तथा तथा वर्ण्यते। तद्विषये अग्रे किञ्चित् पश्यामः। तत्र एतेषां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति वर्तते। एतेषाम् इत्युक्तौ वस्तुतः तत्र षोडशपदार्थाः गणिताः।
प्रमाण प्रमेय संदेह प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानाम् एतेषां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति सूत्रार्थः सामान्यतः वर्ण्यते। तत्र निर्दिष्टेषु षोडशपदार्थेषु आदिमः पदार्थः प्रमाणम्। प्रमाणस्य तत्त्वज्ञानात् एवं रूपेण अन्येषां तत्त्वज्ञानात् निःश्रेयसाधिगमः। तत्र प्रमाणशब्देन किम् अस्माभिः बोध्यम् इति आदौ अस्माभिः ज्ञातव्यं भवति। तत्र प्रमाणशब्देन प्रमाणमिति शब्दः प्रमाकरणं प्रमाणम् इति व्युत्पत्तिः सामान्यतः उच्यते। प्रमाकरणं प्रमाणम्, प्रमायाः करणं प्रमाणम् इत्यर्थः। प्रमा नाम यथार्थज्ञानं, प्रमा इत्युच्यते। यथा अर्थः तथा ज्ञानं, यथार्थज्ञानं। तद् विपरीतज्ञानं यद्भवति तस्य अयथार्थज्ञानम् इति वर्णयति। सः भ्रमशब्देन भिधीयते। प्रमा भ्रमः, valid knowledge, illusion, invalid knowledge। तद् प्रमा भ्रमशब्दौ एवं लोके प्रयुज्येते। प्रमा नाम यथार्थज्ञानम्, अप्रमा इत्यपि उच्यते, भ्रमः इत्यपि उच्यते। तत् अयथार्थज्ञानम्। तथा च प्रमायाः करणं प्रमाणम् इति उच्यते। करणं नाम असाधारणं कारणं। कारणानि बहूनि भवन्ति, तेषु विलक्षणम् असाधारणं यत् कारणं तत् करणम् इति उच्यते। इदानीम् एकम् उदाहरणं ददामि। क्वचित् आम्रवृक्षः वर्तते इति स्वीकुर्मः। इदानीं तत्र आम्रवृक्षस्य उत्पत्तेः कारणं किं किं भवितुमर्हति इत्युक्तौ बहवो विषयाः भवन्ति। पृथ्वी भवति, वायुः भवति, जलं भवति, तेजः भवति, एतत् सर्वं भवति। सेचनं भवति। सर्वापेक्षया मुख्यं कारणं बीजं। तद् असाधारणं कारणम्। साधारणकारणानि बहूनि भवन्ति, परन्तु असाधारणमेकं कारणं भवति, तस्य करणम् इति नाम। तथा च प्रमाकरणं प्रमाणम् इत्युच्यते। भवतु तत्र प्रमाकरणं प्रमाणम् इति एकं लक्षणं। तत्र प्रोपसर्गपूर्वक माङ् धातोः ल्युट् प्रत्ययः भवति। तर्हि प्रमा ल्युट् प्रमाकरणम् इति तत्र शब्दः अस्माभिः निष्पाद्यते। तत्र एतस्य सूत्रस्य व्याख्यानरूपेण उपोद्घातभाष्यं रचितमस्ति। सूत्रस्य अवतारिका इत्युच्यते। तत्र पश्यतु, तत्र सूत्रस्य प्राक् किं वदति? तासां खल्वासां सद्विधानाम् अवगमः इति तत्र अवतारिका सूत्रस्य। तत्र भाष्ये किं वदति इति इदानीं किञ्चित् पश्यामः। सूत्रस्य अर्थावगमात् प्राक् तत्र सूत्रे षोडशपदार्थाः परिगणिताः दृश्यन्ते। तत्र सामान्यतः अर्थः अनन्तरं वस्तुतः कथयामि। वस्तुतः अस्य शास्त्रस्य प्रवृत्तिः एतेषां पदार्थानां परिगणितानां षोडशपदार्थानां व्याख्यानमेव समाप्तं शास्त्रं। प्रमाणस्य तत्र प्रमाणानि कानि भवन्ति? चत्वारि। सामान्यतः प्रमाणशब्देन एविडेन्स् इति लोके व्यवहारः भवति। अत्र किं प्रमाणं, वाट् इस् एविडेन्स् इति तत्र प्रमाणशब्दः लोके प्रयुज्यते।
एविडेन्स् इत्युक्तौ येन प्राप्तं ज्ञानं स्थिरं भवति तदेव खलु. यु वाण्ट् टु बी वेरि श्यूर् यथार्थं ज्ञानं तद् एविडेन्स् इति तद्द्वारा लोके व्यवहारः भवति. तत्र वस्तुतः प्रमाणानि बहुभिः शास्त्रकारैः भिन्नभिन्नतया गणितानि भवन्ति. प्रत्यक्षमात्रं प्रमाणम् इति केचन, प्रत्यक्षमनुमानं च प्रमाणम् इति अन्ये, प्रत्यक्षमनुमानं शब्दश्च प्रमाणम् इति केचन, प्रत्यक्षानुमानशब्दाः प्रमाणानि इति एकं सूत्रमस्ति अग्रे. प्रत्यक्षम् अनुमानम् उपमानं शब्दः इति चत्वारि प्रमाणानि तत्र न्यायशास्त्रविद्भिः अङ्गीक्रियते. अर्थापत्तिः इत्यन्यत् प्रमाणम्, अनुपलब्धिः इत्यन्यत् प्रमाणम् इति अन्ये मन्यन्ते. एवम् एकमारभ्य नवपर्यन्तं प्रमाणानि तत्तच्छास्त्रकृतिः अङ्गीक्रियन्ते. अत्र न्यायशास्त्रे तावत् चत्वारि प्रमाणानि परिगणितानि. तत्र प्रमाणशब्देन एतत् तत्र सामान्यतः आङ्ग्लभाषायां मीन्स् आफ् नालेड्ज् इत्युच्यते, येन ज्ञानं भवति. इदानीं तत्र कक्ष्यायां दिनेशः अस्ति न वा इति ज्ञातुं किं प्रमाणं? चक्षुः प्रमाणं खलु. तत्र सत्त्वासत्त्वे अस्माभिः प्रमाणेन गृह्येते. मीन्स् आफ् नालेड्ज् इति आङ्ग्लभाषायां व्यवहारः. प्रमेयम् इत्युक्तौ यद् वस्तु अस्माभिः ज्ञायते प्रमाणेन तस्य प्रमेयम् इति, आब्जेक्ट् आफ् नालेड्ज्. एतद् प्रमाणं तत् प्रमेयम्. अग्रे संशयः तत्र प्रमेयः कः इत्युक्तौ तत्र बहवो विषयाः यतैः परिगणिताः. अत्र 12 प्रमेयाः परिगणिताः वर्तन्ते. अप्रमेयः इत्युक्ते यः प्रमाणेन न ज्ञायते खलु. तत्र वस्तुतः तत्र प्रमाणम् इति तत्रापि अस्ति खलु. विष्णुसहस्रनामे नहीं प्रमाणं प्राणनिलयः प्राणजीवनः अप्रमेयो ह्यमेयात्मा ईश्वरः अपि ब्रह्म अपि अशब्दमस्पर्शमरूपमव्ययं तथा रसं नित्यमगन्धवच्छेत् अनाद्यनन्तं महतः परं ध्रुवं निचाय्यतं मृत्युमुखात् प्रमुच्यते यत्तदद्रेश्यमग्राह्यमगोत्रमवर्णमचक्षुश्रोत्रं तदपाणिपादम् इत्येवं रूपेण बहवः अर्थाः वर्तन्ते. तद्विषये इदानीं गच्छामि चेत् अन्यत्र भवति. केवलम् एतत् ज्ञातव्यं. केवलं एतावता अस्माभिः ग्राह्यं प्रमाविषयः प्रमेयशब्देन अभिधीयते. येन ज्ञानं भवति तत् प्रमाणं, यस्य ज्ञानं भवति तत् प्रमेयम्. एतावता इदानीम् अस्माभिः ज्ञातव्यं. प्रमाणप्रमेय संशयप्रयोजन. क्षम्यताम्, अहं न जानामि, किन्तु 4 प्रमाणानि सन्ति इति भवान् उक्तवान्. एवं तानि प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः. प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः. एकं सूत्रं, तृतीयं सूत्रं तदेव इति मन्ये. प्रत्यक्ष अनुमान उपमान शब्दाः प्रमाणानि इति एकं सूत्रम्. एतैः न्यायशास्त्रविद्भिः 4 परिगणितानि. तत्र प्रमाणं प्रमेयः, अनन्तरं संशयः इति तृतीयः पदार्थः. संशयः तु अवगतः. अनन्तरं प्रयोजनं इत्युक्तौ पर्पस् इति सामान्यतः उच्यते.
इदानीं भवन्तः सर्वे अत्र उपविष्टाः, प्रयोजनं किम्? ज्ञानसम्पादनं प्रयोजनम्। अस्मिन् देशे समागताः, किं प्रयोजनम्? अर्थसम्पादनं भवतु, तत् प्रयोजनं। प्रमाणं प्रयोजनं। दृष्टान्तः सिद्धान्तः। दृष्टान्तः इति सामान्यतः एग्जाम्पल् इति स्वीकुर्मः। सिद्धान्तः तु थियरी इत्येवं। दृष्टान्तः सिद्धान्तः। अवयवः अवयवाः वस्तुतः अवयवशब्दः अत्र सामान्यतः अंशः पार्ट् भागः इति गृह्यते। एग्जाम्पल् सिमिलर् वस्तुतः दृष्टो अन्तः येन सह दृष्टान्तः इति उच्यते। व्युत्पत्ति दृष्टान्तः इत्युक्तौ अन्तः येन सह। सपोज you want to describe someone, okay, that his thinking is not logical इत्येवं रूपेण कमपि वयं बोधयितुम् इच्छामश्चेत् केवलम् एकमेव वाक्यम् he is just like Rahul Gandhi इति उच्यते चेत् पर्याप्तं। दृष्टः अन्तः। By giving simile we can finish the whole discussion. अतएव दृष्टान्तः विचारस्य अन्तः जिज्ञासायाः अन्तः येन भवति इति इत्यस्मिन् अर्थे दृष्टान्तः इति उच्यते। दृष्टान्तः सिद्धान्तः अनन्तरम् अवयवः। अवयवः इत्युक्तौ वस्तुतः भागः इति सामान्यतः अस्माभिः अवगम्यते। तत्र हस्तः अवयवः, मुखम् अवयवः, नेत्रे अवयवे, शरीरस्य इत्येवं रूपेण अवयवः इति उच्यते। अत्र अस्मिन् सन्दर्भे कः अवयवः विवक्षितः इत्युक्तौ तत्र पञ्चावयवाः भवन्ति न्यायप्रयोगस्य। न्यायप्रयोगः, न्यायशब्दोऽपि अस्माभिः इदानीम् अवगन्तव्यः न्यायशब्दार्थः। परन्तु न्यायप्रयोगः इति लोके उच्यते। तत्र एतैः शास्त्रकृद्भिः पञ्च अवयवाः उच्यन्ते। ते अवयवाः प्रतिज्ञा, लिखतु, प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम् इति भवति। प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम्। निगमनम्। प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनम् इति पञ्च अवयवाः भवन्ति एकस्य वाक्यस्य। अतः पञ्चावयववाक्यम् इति लोके प्रयोगः भवति। अनन्तरं पृच्छतु किमिति वदामि। इदानीम् अवयवः, अनन्तरं तर्कः इति उच्यते। तर्कः दृष्टान्तः पृथक् अस्ति, उदाहरणमपि अन्यत् दृष्टान्त सिद्धान्त अवयव तर्क अनन्तरं निर्णयः। तर्क इत्युक्तौ सामान्यतः तथा उच्यते। वस्तुतः dissection of argument is basically tarkah. Okay? Dissection iti स्वीकुर्मः सम्प्रति। dissection of argument. अनन्तरम् अग्रे क्वचित् उदाहरणं दर्शयामि। अत्र केवलं पदार्थज्ञानम् इदानीं तर्कः, अनन्तरं निर्णयः। प्रत्येकस्य वस्तुतः सूत्रमस्ति, लक्षणमपि वर्तते। अनन्तरं निर्णयः सामान्यतः डेसिशन् इति अस्माभिः गृहीतुं शक्यते। Actually, it is not mere decision; it is both contemplation and decision. इति उभयं तत्र निर्णयशब्देन अभिधीयते। अनन्तरं वादः। अत्र वादः, जल्पः, वितण्डा इति पदार्थत्रयमत्र अस्ति।
वादः जल्पः वितण्डा इति त्रयमपि कथायाः भेदः। कथा नाम सामान्यतः डिस्कशन् इति ग्राह्यं, स्टोरी। तत्र उभयोः पक्षयोः यदा व्यवहारः भवति तदानीं कीदृशो व्यवहारः भवति इति बोधयितुं शब्दत्रयम् एतैः प्रयुज्यते। वादः इति क्वचित् प्रयुज्यते, जल्पः इति कदाचित् प्रयुज्यते, वितण्डा इति कदाचित् प्रयुज्यते। वादः एवं सामान्यतः लक्षणमुच्यते। तत्त्वबुभुत्सु कथा वादः। तत्त्वबुभुत्सु कथा वादः। बुभुत्सुः इत्युक्तौ बोद्धुम् इच्छु। तत्र बुभुत्सु तत्र सामान्यतः लोके वादः इति बहुधा अस्माभिः प्रयुज्यते। तदैव वादः इति वक्तुं शक्यते if the discussion happens to be meaningful and both of them are not wedded to their ideas. अहं मदीयं पक्षम् उपस्थापयामि, भवन्तः भवदीयं पक्षम् उपस्थापयतु, अन्ततो गत्वा अस्माभिः निर्णयः स्वीक्रियते कः पक्षः साधीयान् इति। तादृशकथायाः वादः इति नाम। तत्र उभाभ्यां स्वीयपक्षः निवेदनीयः, परन्तु तत्र आग्रहः नापेक्षितः। एतदेव मया उपस्थापनीयम् इति तत्र तत्त्वबुभुत्सु कथा। इदानीं मया एवं चिन्त्यते, भवता एवं चिन्त्यते इति तत्र उभयोः तत्र आग्रहाभावे वादः इति व्यवहारः। तत्त्वबुभुत्सु कथा। डिबेट् इति वक्तुं शक्नुमः। तत्र बुभुत्सु कथा। Debate is divided into various types. That's what I'm saying. The TV debate. Pranab Goswami. Arnab Goswami. Tatrapi debate bhavati. वादः एव विवादः। वितण्डा कदाचित् भवति, कदाचित् जल्पः भवति। इदानीं जल्पस्य लक्षणं लिखतु। विवादः वादः समानं। विजिगीषु कथा। विजिगीषु कथा जल्पः। विजिगीषु कथा जल्पः इत्युच्यते। विजिगीषु कथा इत्युक्तौ तत्र अन्येन यदुच्यते तत् नैव शृणोति अयम्। So selectively becomes deaf. अन्यस्य पक्षमेव न शृणोति, तत्र किमपि अस्ति न वा इति स्वयं न चिन्तयति। तत्र स्वीयः पक्षः एव उपस्थापनीयः इति आग्रहः यदा भवति तदानीं जल्पः इति उच्यते। वितण्डा इति स्वपक्षस्थापनहीना परपक्षमात्रखण्डनपरा। स्वपक्षस्थापनहीना परपक्षमात्रखण्डनपरा कथा। कन्नडभाषायां वित्तण्डवादः इति वदन्ति। मया यदुच्यते तस्य विपरीतं तया वक्तव्यं, तावदेव, अन्यत् किमपि नास्ति। It is deliberately contrary opinion. यत् अन्यः वदति तत् स्वपक्षस्थापनहीना परपक्षमात्रखण्डनपरा कथा। जल्पः इत्युच्यते। वितण्डा वादजल्पवितण्डा इति जातं वा? अनन्तरं हेत्वाभास। हेत्वाभास इत्युक्तौ फेल्लेशियस् रीसन्। हेत्वाभास हेतुवत् आभासन्ते इति हेत्वाभासः। वस्तुतः न हेतवः भवन्ति। हेत्वाभास। छल जाति निग्रहस्थानानां। छल इति कंप्लेंट इति वक्तुं शक्यते। छल जाति
निग्रहस्थान, दे आर ऑल टेक्निकली डिफाइन्ड. ओके, जातिः इत्युक्तौ तत्र इट इज नॉट जस्ट गोत्व जातिः इट इज समथिंग. सो अस्य वी कैन जस्ट से some pointless argument. Okay, तत् जातिशब्देन वक्तुं शक्यते. अनन्तरं निग्रहस्थानम् इति उच्यते. तत्र रिप्रोच् इति आङ्ग्लभाषायां वदन्ति. तत्र एकत्र गत्वा तदुपरि गन्तुं न शक्यते वादेषु. एवं कल्पना वर्तते. एवं तत्र वस्तुतः एतत् शास्त्रम् एतदर्थं प्रवृत्तं. तत्र अस्माभिः इदानीं यदा पक्षप्रतिपक्ष उपस्थापनं क्रियते तदा केचन नियमाः अस्माभिः परिपाल्याः. नियमानां परिपालनार्थम् एते विषयाः इति अस्माभिः प्रथमतः अवगन्तव्यं भवति इति कृत्वा एतेषां पदार्थानां तत्त्वज्ञानम् अपेक्ष्यते इति कथयति. एतावता इदानीं तत्र पदार्थानां विज्ञानं परिसमाप्य इदानीं भाष्ये प्रवृत्तिं कुर्मः. तत्र प्रथमतः भाष्यपङ्क्तिः एवं वर्तते. प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम्. फर्स्ट सेंटेंस. वात्स्यायन भाष्ये प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति एकं वाक्यम्. तत्र भाष्यस्य सामान्यतः शैली एवं भवति. तत्र एकं वाक्यं वर्णयन्ति. प्रथमतः एकं वाक्यम् उक्त्वा तद्वाक्यघटितं यत् पदं तदादायैव तत्र अग्रे व्यवहारः भवति. तत्र विस्तारः स्वयमेव क्रियते. तदेव स्वपदानि च वर्ण्यन्ते इति वदति. भाष्यं भाष्यविदो. तत्र स्वपदानि च वर्ण्यन्ते इति एतत् सूत्रभूतं वाक्यं भवति. प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति सूत्रभूतं वाक्यं. तस्यैव वाक्यस्य स्वयमेव व्याख्यां करोति अग्रे. न अवगतं महोदय, पुनः वदति वा? वदामि. तत्र प्रथमस्य वाक्यस्य अर्थः मया न वर्णितः. केवलं वाचितं तद् वाक्यम्. अर्थस्य प्रतिपत्तिः अर्थप्रतिपत्तिः. प्रतिपत्तिर्नाम ज्ञानं. प्रतिपत्तिः ज्ञानम्. अर्थस्य प्रतिपत्तिः अर्थप्रतिपत्तिः. इदानीम् अर्थप्रतिपत्तिर्नाम अर्थस्य ज्ञानम्. अर्थो नाम विषयः. अर्थो नाम विषयः. अतएव तत्र एवं वर्तते. भगवद्गीतायां वर्तते इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च. अर्थो नाम सामान्यतः यो विषयः पदार्थः अर्थः इति उच्यते. मीनिङ्ग् इति कश्चन. बहवः अर्थाः भवन्ति अर्थशब्दस्य. अत्र अर्थस्य प्रतिपत्तिः अर्थस्य ज्ञानम्. अत्र इदानीं लैपटॉप अस्ति वा इति पृच्छा भवति चेत् अस्ति इति वदामः. तत्र लैपटॉप इत्यस्य पदार्थस्य अत्र उपलब्धिः सत्वम् अस्ति इति कथम् अवगतं? प्रमाणेन अवगतम्. अत्र विद्यते न वा विद्यते. अत्र एतद् अत्र गिरिः वर्तते इति कथं ज्ञायते? प्रमाणेन अवगतम्. तथा च यद्यद् ज्ञानम् अस्माकं भवति तत्सर्वं प्रमाणमूलकमेव भवति. प्रमाणेन विना अर्थज्ञानं न भवति. तथा च प्रमाणतः अर्थप्रतिपत्तिः इति सामान्यतः अस्य वाक्यस्य अर्थो ज्ञातव्यः. प्रमाणतः. इदानीम् अत्र इदानीं तत्र कक्षा प्रचलति. ब्राह्मी कक्षा प्रचलति. अत्र वयं सर्वे समागताः. तत्र अत्र आगत्य अध्येतव्यम् इति या प्रवृत्तिः अस्मासु जाता सा प्रवृत्तिः
कथं जाता इत्युक्तौ अत्र संस्कृतभारतीद्वारा प्रचारः कृतः कावेरी शिबिरं भविष्यति तत्र एते एते आगत्य पाठयन्ति इमे विषयाः पाठ्यन्ते इति आदौ विज्ञायते। तथा च आदौ अर्थः इत्युक्तौ एतादृशकक्षा अत्र भविष्यति इति अयमपि विषयः अर्थः। तथा च अर्थप्रतिपत्तिः कथं ज्ञातम् इत्युक्तौ प्रमाणतः ज्ञातम्। तत्र पोस्टर् इत्यादिकं यद्वा तद्वा भवतु तत्सर्वं प्रमाणमेव। पोस्टर् सर्वं न प्रमाणम्। तथा च प्रमाणतः अर्थप्रतिपत्तौ इदानीं प्रवृत्तिः जाता। अत्र प्रवृत्तिसामर्थ्यात् तत्र प्रवृत्तिसामर्थ्यात् सामर्थ्यशब्दः समर्थः इति लोके बहुधा अस्माभिः प्रयुज्यते। कः समर्थः? क्षमता इत्युक्तौ तत्र फलोत्पत्तिः यावता भवति तावता अयं कार्यं न परित्यजति। फलसम्बन्धं यः कर्तुं प्रभवति एकस्य कार्यस्य फलम् एकम् उद्दिष्टमस्ति खलु। तत्र फलमुद्दिश्यैव अतएव प्रयोजनमनुद्दिश्य न मन्दोऽपि प्रवर्तते। सा च यत्र यत्र या या प्रवृत्तिः भवति लोके सा सर्वापि प्रवृत्तिः एकं फलमुद्दिश्य प्रवर्तते। इदानीम् आदौ उक्तवन्तः खलु शिबिरस्य प्रयोजनं किम् इति आदौ आरब्धवन्तः। तत्र समर्था इत्युक्तौ वस्तुतः फलसम्बन्धः भवति इत्यर्थः। तथा च समर्था प्रवृत्तिसामर्थ्यात् इत्युक्तौ समर्थप्रवृत्तिजनकत्वात् इत्यर्थः। तत्र प्रमाणम् अर्थवत् इत्युक्तौ अत्र अर्थशब्देन प्रयोजनम् इति अस्माभिः ग्राह्यम्। प्रमाणम् अर्थवत् तत्र अस्य व्याख्या स्वयमेव क्रियते अग्रे, परन्तु सामान्यतः इदानीं ज्ञातम् अस्माभिः। या या प्रवृत्तिः लोके भवति सा सर्वापि प्रवृत्तिः अर्थप्रतिपत्तिपूर्विका। अर्थप्रतिपत्तिश्च प्रमाणेनैव भवति। तेन प्रवृत्त्या तत्र फलम् अस्माभिः सम्पाद्यते। तथा च प्रमाणं वस्तुतः तत्र फलसाधनं प्रति हेतुः भवति इति कृत्वा प्रमाणम् अर्थवत् प्रयोजनवत् इति एवं रूपेण अर्थः अस्माभिः आदौ ग्राह्यः। इदानीं तत्र अग्रे उच्यते स्वयमेव वर्णयन्ति प्रमाणमन्तरेण न अर्थप्रतिपत्तिः इत्युक्तौ अर्थविज्ञानं प्रमाणेन विना न भवति। प्रमाणमन्तरेण न अर्थप्रतिपत्तिः। इदानीम् अस्माभिः ज्ञातव्यं चेत् हौ इस् द हार्ट् फङ्क्षनिङ्ग्। किं कुर्वन्ति? क्वचित् अस्माभिः स्थापयन्ति, तेन किमपि अस्माभिः लभ्यते रेखा। तत्र रेखाप्रतिपत्तिः तस्य भवति। तत्र रेखाप्रतिपत्त्या तदेव अत्र प्रमाणं। तत्र सम्यक् कार्यं करोति न वा करोति तत्र प्रमाणमन्तरेण न अर्थप्रतिपत्तिः। वस्तुतः प्रमाणाभासोऽपि भवति। प्रमाणेन कदाचित् अर्थप्रतिपत्तिः, प्रमाणाभासेनापि अर्थप्रतिपत्तिः, तत् विरुद्धार्थप्रतिपत्तिः भवति। प्रमाणमन्तरेण न अर्थप्रतिपत्तिः। अग्रे वदति न अर्थप्रतिपत्तमन्तरेण प्रवृत्तिसामर्थ्यम्। अर्थविज्ञानेन विना प्रवृत्तिसामर्थ्यं न भवति। प्रमाणेन खल्वयं तत्र प्रमाणेन खल्वयं ज्ञाता अर्थमुपलभ्य तमीप्सति वा जिहासति वा। ईप्सति वा जिहासति वा इत्युक्तौ कोऽर्थः? प्राप्तुम् इच्छा
ईप्सा आप्तुम् इच्छा ईप्सा जिहासति त्यक्तुं त्यक्तुं हातुम् इच्छा हातुम् इच्छा जिहासा आप्तुम् इच्छा ईप्सा इदानीम् एकं विषयम् अवगत्य तत् प्राप्तुं वा इच्छति त्यक्तुं वा इच्छति टेस्ला इति वर्तते कार् तद्विषये अर्थप्रतिपत्तिः भवति क्रेतव्यं न वा अस्माभिः स्थापनीयं न वा इति अनन्तरं प्राप्तुम् इच्छति ईप्सति वा जिहासति वा प्रमाणेन खल्वयं ज्ञाता अर्थमुपलभ्य तम् ईप्सति वा जिहासति वा अनन्तरं तस्य ईप्सा जिहासा प्रयुक्तस्य समीहा प्रवृत्तिः इत्युच्यते तत्र प्रवृत्तिः इत्युक्तौ कश्चन व्यापारः भवति खलु अत्र आगमनं प्रवृत्तिः श्रवणं प्रवृत्तिः इत्येवं रूपेण प्रवृत्तिः यत्र यत्र भवति स्टाक् इन्वेस्ट्मेण्ट् अपि प्रवृत्तिः एव तत्र ईप्सा जिहासा इति आदौ अस्माभिः उक्तम् अत्र कथयति ईप्सा जिहासा प्रयुक्तस्य समीहा प्रवृत्तिः बहवः अध्येतुम् इच्छन्ति खलु परन्तु अध्ययनार्थं न प्रवर्तन्ते सो तत्र ईप्सा शुड् रीच् अ थ्रेशोल्ड् यदि तद् भवति तर्हि प्रवृत्तिः स्वयं भवति even if you stop प्रवृत्तिः भवत्येव तदेव अत्र वदति ईप्सा जिहासा प्रयुक्ता ईप्सा जिहासा प्रयुक्तस्य इदम् एतत् ज्ञातव्यं भवति लोके या प्रवृत्तिः भवतु सा सर्वापि प्रवृत्तिर्वा निवृत्तिर्वा भवतु तत्र काममेव वस्तुतः मूलं भवति काममूलः सन् अयं प्रवर्तते एतद्विषयक इच्छा तत्र इच्छा प्रवृत्तिमपि कारयति निवृत्तिमपि कारयति उभयं कारयति निवृत्तिरपि प्रवृत्तिरेव प्रकारान्तरेण प्रवृत्तिः अत्र किं वदति ईप्सा जिहासा प्रयुक्तस्य समीहा प्रवृत्तिः ईप्सा प्रयुक्तस्य प्रयुक्ता मीन्स impelled by so there is a certain desire the desire when it reaches a certain threshold it pushes him into some activity pravritti so getting into the activity is what is called pravritti so antatah kachana ichha vartate the desire creates a certain impulse which sets this fellow into activity. Tadeva atra jihasa hatum ichha. I want to leave this company. I want to leave this marriage. Tatra bhi jihasa. Adau ipsa anantaram jihasa. यद्वा तद्वा भवतु प्रयुक्ता किं उक्तवान् प्रयुक्ता मीन्स् impelled by there is a certain prerana इच्छा शक्ति क्रिया शक्ति तत्र ईप्सा जिहासा प्रयुक्तस्य समीहा is that threshold deep desire which makes him set into the activity समीहा प्रवृत्तिः इत्युच्यते that is what is called pravritti getting into the activity threshold the deep desire which pushes you into पठितुमिच्छामः कदाचित् इदानीं एतत् अवगन्तव्यमेव इति या भावना भवति येन प्रवृत्तिः भवति सा समीहा इति उच्यते
अनन्तरं इप्सायाः समीहा न भवति चेत् जिहासा भवति। ईप्सायाः संज्ञा न भवति चेत् प्रवृत्तिः न भवति, अपि च जिहासा भवति। जिहासा भवति इति वक्तुं न शक्यते। इदानीं प्रवृत्तिः न भवति तावदेव वक्तव्यम्, अप्रवृत्तो भवति तावदेव। मयापि एवं तत्र क्रियते। यदा अहं शास्त्रम् अधीतवान् तदानीं परीक्षां लिखामि, तस्मिन्नेव दिने मया सङ्कल्पः क्रियते, इतोपि यदि मया सम्यक् अधीतं स्यात् तर्हि इतोपि सम्यक् लिखितं स्यात्, अतः अग्रिमे पक्षे सम्यक् करणीयमिति तस्मिन् दिने सङ्कल्पः भवति। इतः आरभ्य षड्मासपर्यन्तं पठामि इति, परन्तु मासद्वये एव अध्ययनं भवति अग्रे। प्रवृत्तिः भवतु। इदानीं तत्र अग्रे उच्यते सामर्थ्यं पुनः अस्याः फलेन अभिसम्बन्धः इति उच्यते। प्रवृत्तिसामर्थ्यम् इत्युच्यते खलु। तत्र प्रवृत्तेः सामर्थ्यम् इत्युक्तौ अर्थेन सह सम्बन्धः, फलेन सह सम्बन्धः, तदेव सामर्थ्यम् इत्युच्यते। प्रवृत्तिसामर्थ्यात् इति तत्र प्रयोगः। सामर्थ्यं नाम अर्थेन तत्र फलेन अभिसम्बन्धः सामर्थ्यम् इत्युच्यते। समीहमानः तम् अर्थम् अभीप्सन् जिहासन् वा तमर्थम् आप्नोति जहाति वा। समीहमानः, the one who has a passion, deep desire to achieve, सः किं करोति? अर्थम् अभीप्सन् जिहासन् वा तमर्थम् आप्नोति जहाति वा। तमर्थम् आप्नोति जहाति वा। अनन्तरम् अर्थस्तु इति अग्रे वदति। अर्थवत् इति अग्रे अस्ति वाक्ये। पश्यतु, प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति वाक्यं। तदानीम् अर्थवत् इत्युक्तौ किम् अस्माभिः ज्ञातव्यं भवति? अर्थशब्देन किम् उच्यते इति वदति। अत्र अर्थशब्देन सुखं सुखहेतुश्च दुःखं दुःखहेतुश्च इति कथयति। अर्थवत् सुखम्, अर्थशब्देन सुखं सुखहेतुः, दुःखं दुःखहेतुः इति उभयं ग्राह्यम्। सोऽयं प्रमाणतः प्रमाणार्थः प्रमाणः सोऽयं प्रमाणार्थः अपरिसङ्ख्येयः प्राणभृद्भेदस्य अपरिसङ्ख्येयत्वात् इति कथयति। सोऽयं प्रमाणार्थः अपरिसङ्ख्येयः मीन्स् इट् इस् अनकाउंटेबल। अर्थशब्देन सुखं सुखहेतुः दुःखं दुःखहेतुश्च इत्युक्तम्। इदानीं तत्र प्रश्नः भवितुमर्हति, चतुर्धा भवता एव उक्तं, कथम् अपरिसङ्ख्येयः इत्युच्यते? अर्थवत् इत्यत्र प्रमाणम् अर्थवत्। तत्र अत्र उच्यते प्राणभृद्भेदस्य अपरिसङ्ख्येयत्वात् इति हेतुः। सामान्यतः अस्माभिः विभागः कृतः, परन्तु किं कस्य सुखम् इति वक्तुं न पार्यते। सुतः यत् सुखम् एकस्य तदेव दुःखम् अन्यस्य। सुखं सुखहेतुः दुःखं दुःखहेतुश्च इति चतुर्धा यद्यपि अर्थशब्दः, परन्तु तत्र इमे प्राणभृन्भेदस्य अपरिसङ्ख्येयत्वात्। यतः पुरुषाः भिद्यन्ते, अतः तत्र आसक्तिः क्वचित् कस्मिंश्चित् विषये भवति, तस्यैव पुनः अग्रे अनासक्तिः भवति। वस्तुतः मया बाल्यवयसि अहम् इदानीं स्मरामि,
तत्र पटाकादिकं तत्र मह्यम् अल्पमेव लब्धं 25 रूप्यकस्य कृते एव मम पितरः तदानीम् अनुमतिं दत्तवन्तः तस्य तावत् 500 रूप्यकस्य कृते तत्र अधिका आसक्तिः आसीत् सुखम् इति भावना इदानीं तदेव दुःखं भवति सुखं सुखहेतु तत्र एकस्यैव तत्र कदाचित् कालव्यत्यासेन कालभेदात् स्थलभेदात् बुद्धिभेदात् अर्थस्तु सुखं सुखहेतुः दुःखं दुःखहेतुश्च सोऽयं प्रमाणार्थः इति प्रमाणम् अर्थवती इत्युक्तं प्रमाणेन यत् प्राप्यते सः अर्थः प्रमाणार्थो नाम प्रमाणेन लब्धः अर्थः इदानीं प्रमाणमन्तरा अर्थप्रतिपत्तिः न भवति अर्थप्रतिपत्तमन्तरा प्रवृत्तिः न भवति प्रवृत्तिमन्तरा सामर्थ्यं फलं न भवति अतः प्रमाणेनैव एतत् सर्वं भवति इति कृत्वा एतत् सर्वं वस्तुतः प्रमाणमूलकम् इति वदति तत्र च कथयति तत्र अर्थः अपरिसङ्ख्येयो भवति कुतः प्राणभृद्भेदस्य अपरिसङ्ख्येयत्वात् प्राणभृत् इत्युक्तौ तत्र प्राणं बिभर्ति इति प्राणभृत् पुरुषाणाम् इत्यर्थः पुरुषाणाम् अपरिसङ्ख्येयत्वात् प्रमाणार्थोऽपि अपरिसङ्ख्येयः भवति इदानीं तत्र पश्यतु एतावता अहं भाष्यं परित्यज्य तत्र व्याख्याने एतदपेक्षया बहु सम्यक् अस्ति तत्र पश्यतु न्यायवार्तिकम् इति अग्रे अस्ति कथं भवति इति सूचयितुं पुटपञ्चकानन्तरं वार्तिकम् उद्योतकरेण एवं लिख्यते यदक्षपादः प्रवरो मुनीनां शमाय शास्त्रं जगतो जगाद कुतार्किकाज्ञाननिवृत्तिहेतुः करिष्यते तस्य मया निबन्धः इति आदौ तत्र अयं सम्प्रदायः वर्तते यस्य ग्रन्थस्य व्याख्या क्रियते तं प्रणमन्ति आदौ अतः अत्र लिखन्ति यदक्षपादः प्रवरो मुनीनां शमाय शास्त्रं जगतो जगाद शास्त्रं जगाद कुतः जगाद कुतः शमाय शमाय जगाद कस्य शमाय मुनीनां प्रवरः इति अक्षपादस्य विवरणं सो प्रवरो नाम श्रेष्ठः मुनीनां प्रवरः यः अक्षपादः सः शास्त्रं जगाद जगतः शमाय जगाद जगतः शमाय so this is something which has been stated as the purpose तत्र सर्वेषां शमः इत्युक्तौ बहवः अर्थाः भवन्ति अत्र तावत् दुःखहानम् इति स्वीकुर्मः दुःखान् निवृत्तिः इति शमशब्देन अस्माभिः ग्राह्यः शम दम इत्युच्यते खलु कुत्र उच्यते षट् सम्पत्ति शमादिषट्कसम्पत्तिः शमदम उपरति तितिक्षा श्रद्धा समाधानम् इति तत्र उच्यते
तत्र शमो नाम वस्तुतः तत्र इन्द्रियनिग्रहः, तदेव शमशब्देन अस्ति। इन्द्रियस्य प्रवृत्तिरेव भवति चेत् कुतः दुःखं वा सुखं वा भवति? न भवत्येव। दुःखहानिः स्वयं भवति। अतएव इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च इति भगवद्गीतायां। तत्र शमाय इत्युक्तौ इन्द्रियाणाम् इत्यर्थः। तत्र इन्द्रियाणाम् उपरतिः एव शमशब्देन अभिधीयते। तत्र जगतः शमाय इत्युक्तौ तत्र शमशब्देन दुःखनिवारणम् इति अस्माभिः अत्र अस्मिन् अवसरे ग्राह्यम्। जगतः शमाय शास्त्रं जगाद इति वदति। कुतार्किकाज्ञाननिवृत्तिहेतुः करिष्यते तस्य मया निबन्धः। तेन को लाभः इत्युक्तौ कुतार्किक अज्ञाननिवृत्तिहेतुः। शास्त्रस्य प्रयोजनं illogical argument which is born out of ignorance, तस्य निवृत्तिहेतुः भवति इति अभिप्रायः। कुतार्किकाज्ञाननिवृत्तिहेतुः करिष्यते तस्य मया निबन्धः इति अग्रे प्रतिज्ञां कुर्वन्ति। तस्य व्याख्या मया इदानीम् आरभ्यते इति अभिप्रायः। तत्र जगतः शमाय इति केचन तत्र अग्रे केचन व्याख्यातारः एवं वदन्ति। जगतः शमाय इत्युक्तौ जगतः एव दुःखस्य उपशमः येन भवति इत्युक्तौ कः अधिकारी इत्युक्तौ सर्वे जनाः जगति विद्यमानः इति अभिप्रायः। तत्र अधिकारिभेदेन भाव्यं न वा इति भगवद्गीतायाम् अस्ति खलु। इदं ते नातपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यसूयति। भगवद्गीता कंठस्थीकृत्य परीक्षा दत्ता। इदं ते नातपस्काय न भक्ताय कदाचन। तत्र एकैकस्य शास्त्रस्य एकैकः अधिकारी भवति। तत्र यत्र कुत्रापि भवतु, तत्र तव प्रवेशः विवक्षितश्चेत् इष्टश्चेत् तस्य अधिकारित्वं प्रथमतः सम्पादनीयं भवति, नो चेत् प्रवेशः न भवति। तद्वत् शास्त्रेऽस्मिन् प्रवेष्टुं सर्वेषाम् अधिकारित्वं दत्तं वा इति प्रश्नः उदीयात्। जगतो जगाद इत्युक्ते अधिकारिभेदेन विना कथं सर्वेषां कृते दत्तवान् इति कश्चन प्रश्नः भवितुम्। तत्र द्विधा त्रिधा समाधानं कुर्वन्ति आचार्याः। एकं तु समाधानम् उच्यते, ते तपोधनाः भवन्ति, अतः सर्वेषां कृते दातुं प्रभवन्ति इति कृत्वा तत्र कोऽपि दोषः नास्ति इति एकं समाधानम्। अपरश्च दोषः, तेन वस्तुतः ग्रन्थः रचितः, परन्तु साक्षात् तस्य बोधनं सर्वेषां कृतम् इति नास्ति इत्यपि कथयन्ति द्वितीयं समाधानं। तत्र प्रथमसमाधाने कश्चन दृष्टान्तः, कथं तैः सर्वं दातुं शक्यते, मयापि सर्वं क्रियते वा। तदानीं ते वदन्ति, एकः दृष्टान्तः मया पठितः, समीचीनम्। इदानीं गजः वर्तते, भुक्तस्य अन्नस्य पाकः केन भवति? शास्त्रदृष्ट्या वदन्ति औदर्यम् अग्निः, जाठराग्निः इत्युच्यते खलु। जाठराग्निः, जाठराग्निः प्राणिमात्रे वर्तते खलु, प्राणिमात्रे वर्तते। अतः एते पृच्छन्ति, गजः अश्वत्थवृक्षस्य काष्ठं भुक्त्वा तस्य जाठराग्निः तं पचति इति कृत्वा अस्माभिः अपि तत् कर्तुं शक्यते वा? जाठराग्नेः समानत्वेपि तेन तत् कर्तुं शक्यते, न तु अस्माभिः कर्तुं शक्यते इति किमपि समाधानम् एते आचार्याः कथयन्ति। तत्र इदानीं न प्रविशामः। शमाय शास्त्रं जगतो जगाद इति वर्तते।
कुतार्किका ज्ञाननिवृत्तिहेतुः करिष्यते तस्य मया निबन्धः। अत्र पश्यतु, प्रथमं वाक्यम् एवमस्ति, तत् सावधानतया ग्राह्यम्। प्रमाणादिपदार्थतत्त्वज्ञानान् निःश्रेयसाधिगमः इत्येतत् शास्त्रस्य आदिसूत्रम् तस्य अभिसम्बन्धवाक्यम्। किं सूत्रमासीत्? प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्त अवयवतर्क तत्र हेत्वाभासच्छलजातिनिग्रहस्थानानां तत्त्वज्ञानान् निःश्रेयसाधिगमः इति सूत्रम्। तत्र किं वदति? प्रमाणादिपदार्थतत्त्वज्ञानात् निःश्रेयसाधिगमः इत्येतत् शास्त्रस्य आदिसूत्रम्। आदिसूत्रं यत् वर्तते तस्य अभिसम्बन्धवाक्यम्। कोऽर्थः? अभिसम्बन्धवाक्यम् इति तत्र तस्य इति शब्देन शास्त्रस्य इति ग्राह्यम्। शास्त्रस्य अभिसम्बन्धवाक्यम् इत्युक्तौ अभिसम्बन्धो नाम अभिमतः सम्बन्धः। सो अभिमतः सम्बन्धः अभिसम्बन्धः। तत्र अभिसम्बन्धो नाम अत्र पश्यतु, तत्र एकैकस्य शास्त्रस्य एकैकं प्रयोजनं फलं भवति। तत्र शास्त्रकृता आदौ शास्त्राध्ययनप्रयोजनं वक्तव्यं, तस्य सम्बन्धश्च वक्तव्यो भवति इति कृत्वा तत्र फलेन यः सम्बन्धः भवति सोऽपि अत्र सूत्रे एव निवेशितः इति बोधयितुम् अभिमतः यः सम्बन्धः निःश्रेयसरूपसम्बन्धः तत् अनेन भवति इति आदौ सूत्रे एव सम्बन्धः सूचितः इति बोधयितुं सूत्रमेव अभिसम्बन्धवाक्यं भवति। हेतुहेतुमद्भावः अत्र सम्बन्धः। तथा च तत्त्वज्ञानं हेतुः, निःश्रेयसप्राप्तिः फलम् इति हेतुहेतुमद्भावः सम्बन्धः यः वर्तते तत् अनेन वाक्येनैव सूचितं, सूत्रेणैव सूचितम् इति वदति। प्रमाणादिपदार्थज्ञानान् निःश्रेयसाधिगमः इत्येतत् शास्त्रस्य आदिसूत्रं तस्य अभिसम्बन्धवाक्यम् इति वदति। अनन्तरं प्रमाणतः अर्थप्रतिपत्तौ इत्येवमादि। इदानीं तत्र सूत्रगतं पदम् आदाय तत्र सूत्रेण किं सूचितम् इति आदौ सूचयति। तदनन्तरम् एतत्तु वार्तिकं भाष्यम् आदाय एव तत्र अग्रे गन्तव्यम् इति कृत्वा भाष्यगतं वाक्यम् अग्रे नयति। प्रमाणतः अर्थप्रतिपत्तौ इति भाष्ये आदिमपङ्क्तिः। प्रमाणतः अर्थप्रतिपत्तौ प्रवृत्तिसामर्थ्यात् अर्थवत् प्रमाणम् इति वाक्यम्। अतः तं वाक्यमादाय अत्र कथयन्ति प्रमाणतः अर्थप्रतिपत्तौ इत्येवमादि तस्य अनुसन्धानवाक्यम् शास्त्रस्य पुरुषश्रेयोभिधायकत्वात् इति। तत्र अनुसन्धानम् इत्युक्तौ सामान्यतः रिसर्च् इति उच्यते। पुनः पुनः चिन्तनं कृत्वा अत एव मनननिधिध्यासनम् इत्यादिकम् उच्यते। तत्र उक्तस्य विषयस्य पुनः अग्रे इतोपि किञ्चित् वदामि तस्य विषये। सम्प्रति इदानीं पश्यतु, अर्थप्रतिपत्तौ इत्येवमादि इत्युक्तौ आदिमं वाक्यं तत्र यद्वर्तते तत् तस्य अनुसन्धानवाक्यम् इत्युक्तौ उक्तस्य अर्थस्य पुनः सन्धानं करोति। सन्धानं नाम असोसियेशन्। अनुसन्धानम् इति अग्रे किञ्चित् अहं तत्र बोधयामि। सम्प्रति एतत् शृण्वन्तु। तत्र शास्त्रस्य पुरुषश्रेयोभिधायकत्वात्
तत्र शास्त्रस्य पुरुषश्रेयोभिधायकत्वात् शास्त्रं किमर्थं प्रवृत्तम् इत्युक्तौ पुरुषश्रेयसे प्रवृत्तम् यद्यद्भवतु तत्सर्वं शास्त्रं वस्तुतः चतुर्धा एते विभजन्ति एतत् शास्त्रम् अत्र व्याख्यादिकम् अग्रे अहं सूचयामि पङ्क्तिमाला एव सूचयामि तत्र एवम् अस्माकं संशयः भवितुमर्हति इदं शास्त्रं किमर्थं प्रवृत्तम् अन्यच्च किं शास्त्रमस्ति इति एतत् वस्तुतः आध्यात्मशास्त्रम् इत्यपि वक्तुं शक्यते अस्माभिः तत्र अर्थशास्त्रे वयं पश्यामः तर्हि एकं पद्यमेवमस्ति आन्वीक्षिकी त्रयी विद्या केनापि उक्तं वा आन्वीक्षिकी त्रयी वार्ता आन्वीक्षिकी त्रयी वार्ता दण्डनीतिश्च शाश्वती आन्वीक्षिकी त्रयी वार्ता दण्डनीतिः इति एतत् चतुष्टयं तत्र परिगणितमस्ति भिन्नभिन्नतया तत्र आन्वीक्षिकी इति शब्देन न्यायशास्त्रं तैः गृह्यते आन्वीक्षिकी त्रयी वार्ता दण्डनीतिः इति तत्र एकैकस्य शास्त्रस्य एकैकं तत्त्वज्ञानं भवति एकैकं फलं भवति निःश्रेयसः तत्र इति एकैकस्य शास्त्रस्य एकैकं तत्त्वज्ञानम् एकैकं फलम् इति वर्णयन्ति यद्वा तद्वा भवतु शास्त्रं पुरुषश्रेयोभिधायकं भवति सामान्यतः शास्त्रस्य पुरुषश्रेयोभिधायकत्वात् तत्र पुरुषश्रेयसम् एव शास्त्रम् अभिधत्ते इति अस्मात् वाक्यात् अस्माभिः अवगन्तव्यं भवति तत्र सूत्रे यन्निर्दिष्टं तत् प्रमाणप्रमेयसंशय इत्यारभ्य तत्र प्रमाणादीनां तत्त्वज्ञानात् निःश्रेयसाधिगमः इति सूत्रेण यत् सूचितं तस्यैव प्रकारान्तरेण प्रमाणस्य अवगमेन कथम् अर्थवत् प्रमाणं भवति इति एतैः तत्र भाष्ये सूचितम् इति तस्य अनुसन्धानं तत्र अनुसन्धानवा तत्र अनुसन्धानार्थम् एतत् इति द्वितीये शास्त्रस्य पुरुषश्रेयोभिधायकत्वात् किं नाम शास्त्रम् अत्र वदति शास्त्रं पुनः प्रमाणादिवाचकपदसमूहः शास्त्रम् इत्युक्तौ किं प्रमाणादिवाचकपदसमूहः प्रकृते अन्यस्मिन् शास्त्रे अन्यत् स्यात् सामान्यतः अस्मिन् शास्त्रे प्रकृतसन्दर्भे किम् इत्युक्तौ प्रमाणादिवाचकपदसमूहः प्रमाणम् इत्युक्तौ चतुर्धा भवति तस्य लक्षणं तस्य लक्षणं तस्य लक्षणं तस्य लक्षणम् इत्येवं रूपेण अग्रे गम्यते तथा च प्रमाणादिवाचकपदसमूहः अत्र शास्त्रम् व्यूहविशिष्टः इत्युक्तौ दे हेव् बीन् क्लब्ड टुगेदर सो व्यूहा ग्रूपिंग a set of sentences which have been grouped together to explain this is shastram किं नाम पदम पदम पुनः वर्णसमूहः वर्णसमूहः पदम देन पदसमूहः सूत्रम सूत्रसमूहः प्रकरणम प्रकरणसमूहः आह्निकम् आह्निकसमूहः अध्यायः पञ्चाध्यायी शास्त्रम् एतत् शास्त्रं पञ्चाध्यायी भवति एतत् शास्त्रं पञ्चाध्यायी तत्पदार्थाः प्रमाणादयः तस्य शास्त्रस्य पदानाम् अर्थाः प्रमाणादयः षोडशात्मानः तच्छास्त्रं पुरुषश्रेयः अभिधत्ते इत्येतावता इदानीं तिष्ठतु कः समयः जातो वा कदा कदा